अथ श्रीकृष्णकवचम्। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम्। कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननम् राजीवलोचनं राजद्वेणुना भूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभः पृष्ठं जगनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवा पायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम् कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननम् राजीवलोचनं राजद्वेणुना भूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभः पृष्ठं जगनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवा पायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं
प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद्वेणुना भूषिताधरम् दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गिर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवा पायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद्वेणुना भूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गिर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवा पायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः
सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम् कान्तारे पथिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलम् बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननम् राजीवलोचनं राजद्वेणुना भूषिताधरम् दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसम् भूभारहरणोद्युक्तं कृष्णं गिर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभा पृष्ठं जगनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम् कान्तारे पथिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद्वेणुना भूषिताधरम् दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गिर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभा पृष्ठं जगनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः
सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम् कान्तारे पथिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद्वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवा पायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम् कान्तारे पथिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद्वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवा पायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः
सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिर्विजयप्रदम् कान्तारे पथिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद्वेणुना भूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गिर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहितकर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षौ दन्तिवरान्तकः भुजौ चाणूरहालिर्मे करौ कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणी वल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहित चरणौ यादवः पातु पातु विघ्नोऽखिलं वपुः दिवा पायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीरिः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् कृष्णभक्तिं समाप्नुयात्